श्री सूर्याष्टकम् आदिदेव नमस्तुभ्यां प्रसीद मम भास्कर दिवाकर नमस्तुभ्यां प्रभाकर नमोस्तुते सप्ताश्वारथमारूढां प्रचण्डां कश्यपात्मजां श्वेतपद्माधरां देवां तां सूर्यां प्रणमाम्यहं लोहितां रथमारूढां सर्वलोकपितामहं महापापहरां देवां तां सूर्यां प्रणमाम्यहं त्रैगुणं च महासूरां ब्रह्मा विष्णु महेश्वरां महापापहरां देवां तां सूर्यां प्रणमाम्यहं बृंहितां तेजपुञ्जं च वायुराकाशमेव च प्रभुं च सर्वलोकानां तां सूर्यां प्रणमाम्यहं बन्धुका पुष्पसङ्काशां हारकुण्डलभूषितां एकचक्रधरां देवां तां सूर्यां प्रणमाम्यहं तां सूर्यां जगत्कर्तारां महातेजः प्रदीपनां महापापहरां देवां तां सूर्यां प्रणमाम्यहं तां सूर्यां जगतां नाथः ज्ञानविज्ञानमोक्षदां महापापहरां देवां तां सूर्यां प्रणमाम्यहं सूर्याष्टकं पठे नित्यां ग्रहपीडाप्रणाशनम् आपुत्रो लभते पुत्रां दरिद्रो धनवान् भवेत् आमिषां मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद् रोगी जन्म जन्म दरिद्रता स्त्रीतैला मधुमांसानि यस्ताजेत्तु रविर्दिने न व्याधि शोकदारिद्र्यं सूर्यालोकां सागच्छति इति श्री शिव प्रोक्तां सूर्याष्टकं सम्पूर्णम्। ओम।